नमस्कारः संस्कृत रसास्वादोत्सुकाः प्रियदर्शकाः अभिवादनम् अस्मदीयः संस्कार संपन्नः भारतदेशः गणतंत्रत्वेन राजते गणतंत्रस्य च प्रवर्तन सूचकः गणतंत्र दिवसोत्सवः आसन्न प्रायोस्ति आगामिनं सप्तषष्टितमं गणतंत्र दिवसमुपलक्ष्य एतत् देशीयाः सर्वेपि लोकाः विदेशेषु च निवसन्तः सर्वेपि भारतीयाः अभिनन्द्यन्ते अस्माभिः राष्ट्रियं पर्व इदं भारतवर्षाय निःशेष विश्वाय चापि मांगल्यकरं भवतु इत्येव अस्मदीया मनोकामना संजय कस्यचिदपि राष्ट्रस्य प्रतिष्ठा परिचयश्च तत्रत्य लोकानां भावि प्रजानां च आचरणे नैव परिज्ञायते त्यागमयी भारतीय संस्कृतिः सत्यं वदसि त्याग परोपकार भावौ भारतीयानां व्यवहारेषु ओतप्रोतौ स्तः परोपकार भावना एव अद्भुत साहसिक कार्यं विदधानाः बालाः गणतंत्र दिन प्रसंगे अस्मदीय प्रशासनेन बहुमान्यन्ते उचितमेव परोपकारस्तु प्राचीन कालादेव सुभाषितेष्वपि संस्थितोऽस्ति अस्मदीयं च अद्यतन सुभाषितमपि इदमेव लक्षयति पिबन्ति नद्यः स्वयमेव नाम्भ स्वयं न खादन्ति फलानि वृक्षाः नादन्ति शस्यं खलुवारिवाहाः परोपकाराय सतां विभूतयः जैसे नदियां अपना जल स्वयं नहीं पीती वृक्ष अपने फल स्वयं नहीं खाते बादल अपने जल से सींचे गए अनाज को स्वयं नहीं खाते निश्चय ही परोपकार सज्जनों का ऐश्वर्य है Just as rivers do not drink their own water, trees do not consume their own fruit, and the clouds do not devour the crops they raise, so also the wise always dispense their wealth for the welfare of others. Riche, nadyah vrikshah meghaschapi parahita karinah, prakritirapi asman parupkarameva sikshayati. जीवनस्य प्रत्येकमपि प्रसंगे तु परोपकार भावनेयं सर्वत्र दरीदृश्यते तर्हि अस्माभिरपि अस्मदीय दर्शकेभ्यः वैश्विक वृत्तजातं संसूच्य गुणोयम् अनुसर्तव्यः तदर्थमेव सन्ति प्रवाही वार्ताः प्रधानमंत्री नरेंद्र मोदी नवदिल्ल्यां दुर्गा सप्तशत्याः विशिष्टं सचित्र संस्करणं विमोचितवान् पुस्तकमिदं विदुषा संदीप जोशिना संकलितं यस्य प्राशस्यं विदधानेन श्रीमोदिना भारतीय रिक्थवर्गे प्रलेखनस्य महत्ता विशदिता भारतीयान्तरिक्षानुसंधान संघटनेन श्रीहरिकोटातः IRNSS-1E इत्याख्योपग्रहं सफलतया प्रक्षेप्य पृथिव्याः कक्षे च स्थापितः एतदुपग्रहेण भारतस्य क्षेत्रीय संचरणतन्त्रम् इतोप्यधिकं सुदृढं स्यात् पाकिस्तानस्य वाचा खान इत्याख्ये विश्वविद्यालये आतंक्याक्रमणेन प्रायशः 25 कतिपये च व्रणिताः आक्रमणकाले विश्वविद्यालयेऽस्मिन् 3,000 यावत् विद्यार्थिनः उपस्थिताः आसन् ऑस्ट्रेलिया भारत देशयोर्मध्ये प्रचलन्ती पञ्चैक दिवसीय क्रिकेट श्रृंखला ऑस्ट्रेलिया देशेन विजिता भारतीय पैनोरमा चलचित्र समारोहे विगते 19 दिवसे 15-2000 वर्षस्य भारतीय चलचित्राणां सार्वजनीनं प्रदर्शनम् अभवत् अवसरेस्मिन् तृतीय संस्कृत चलचित्रं प्रियमानसं प्रदर्शितम् चलचित्रमिदं 17 शताब्दस्य प्रथित कवेः उन्नाई वैरियर इत्यस्य जीवने आधारितं वर्तते चलचित्रेस्मिन् कला संगीतयोः विशुद्ध स्वरूपेण सह संवादानां स्पष्टता कथकली नृत्य दृश्यानां च विपुलता वर्तते केरल राज्यांतर्गतेन कालिकट विश्वविद्यालयीय संस्कृत विभागेन विगत 20 नाट्यशास्त्रस्य एकस्याः एव अभिनव भारती नाम टीकायाः शास्त्रीय विचारसारान् पाठ परम्पराश्च अधिकृत्य राष्ट्रीय विचार संगोष्ठी काचित् समायोजिता अत्र मान्यैर्विद्वद्भिः टीकायाः अस्याः वैशिष्ट्यानि समग्रतः समुपस्थापितानि कालिकटस्थ संस्कृत विभागेनैव विगत सप्ताहे शास्त्रीय विषयाणां शिक्षण प्रविधिः इति शीर्षकान्विता एका कार्यशाला समनुष्ठिता
यत्र केरल राज्यीय विविध महाविद्यालयीयाश्च आचार्याः प्रतिभागिनश्च संस्कृत शास्त्र संबद्धं शिक्षण प्रविधि विषयं चर्चितवन्तः। राष्ट्रीय संस्कृत संस्थानस्य मुंबई परिसरेण जनवरी मासस्य 18 दिनांकतः 22 दिनांकं यावत् प्रचलिता 5-दिवसीया शास्त्रीया राष्ट्रीय संगोष्ठी समायोजिता। शिक्षा ज्योतिष व्याकरण आधुनिक शास्त्राण्याधृत्य विशिष्ट व्याख्यानमालया अत्रत्यैः समागतैश्च विद्वद्भिः स्वीय प्रस्तुतिर्विहिता। संजय, अपि जानासि आजाद हिंद फौज? सम्यक् जानामि। नेताजी सुभाष चंद्र बोस स्थापिता भारतस्य स्वाधीनतायै कृतसंकल्पा वीरचमू आसीदियम्। अद्य तु सुभाष चंद्र बोसस्य जयंती वर्तते, तस्यैव जीवन दर्शकं विवरणमेकं अत्र प्रस्तूयते। खुशी के गीत गाए जा, ये जिंदगी है आम की, दुखों में पे लुटाए जा, कदम कदम बढ़ाए जा, खुशी के गीत गाए जा, ये जिंदगी है आम की, दुखों में पे लुटाए जा। तुम मुझे खून दो, मैं तुम्हें आजादी दूंगा। घोषमेनम उच्चरवैः आघोषयतः, स्वाधीनता संगरे अभिनव स्फूर्ति प्रचोदकस्य, क्रांतिकारिणः नायकस्य नेताजी सुभाष चंद्र बोसस्य जन्म 1798 वर्षे जनवरी मासीये 23 दिने ओडिशा राज्ये कटक नगरे अभवत्। तस्य प्राथमिकाध्ययनं तत्रैव समपद्यत। ततोनन्तरं सुभाषेण कलकत्ता विश्वविद्यालये विद्यार्जनं कृतम्। 1921 वर्षे तेन स्नातक परीक्षायां प्रथम श्रेणिकं यशः अधिगतम्। तदग्रिमे च वर्षे भारतीय नागर सेवा परीक्षायां असौ चतुर्थ क्रमांके चितः। तथापि अत्यल्प कालानन्तरमेव सुभाषः भारतीय नागर सेवायाः नियोगमेनं परित्यक्तवान्। 38-21 वर्षे कांग्रेस दलीये वार्षिकाधिवेशने सुभाषचन्द्रः दलस्य अध्यक्षपदाय निर्वाचितः, परन्तु पक्षाभ्यन्तरीण मतभेदाननुसृत्य तेन तदनुवर्तिनी वर्षे एप्रिल मासीये 31 दिने पदभारोऽयम् उत्सृष्टः। तस्मिन्नेव वर्षे तेन फॉरवर्ड ब्लॉक नामकं स्वीयं स्वतंत्र दलमेकं निस्थापितम्। द्वितीय विश्वयुद्धारम्भात् प्रागेव फॉरवर्ड ब्लॉक दलेन स्वतंत्र राजनीतिक दलत्वेन स्वाधीनता संग्रामं जवयितुं स्वीय प्रयासाः समेधिताः। ब्रिटिश प्रशासनेन सुभाषचन्द्र सहिताः फॉरवर्ड ब्लॉक दलीयाः सर्वेऽपि प्रमुख नेतारः निगडिताः। 20th शताब्दे 41 वर्षे जनवरी मासीये 16 दिने आरक्षिबलं दिग्भ्राम्य सुभाषचन्द्रः निगडबन्धनम् उच्छेद्य रूस मार्गेण जर्मनी राजधानीं बर्लिन नगरीं सम्प्राप्तः। 20th शताब्दे 43 वर्षे अक्टोबर मासे 21 दिने तेन सिंगापुरे स्वाधीन भारतस्य अस्थायी प्रशासनं स्थापितम्। 20th शताब्दे 45 वर्षे अगस्त मासीये 18 दिने सुभाषचन्द्र बोसः विमानद्वारा यात्रारतः आसीत्, परन्तु दैवदुर्विपाकात् असौ घटनायामस्यां विलुप्तः। तत्पश्चाच्च तद्विषये किं घटितं, का वा तस्य अवस्थितिः इत्येतत् सर्वं गूढरहस्यजातमिव वर्तते। पश्चिमबंगाल प्रशासनेन कतिचित् कालपूर्वं सुभाषचन्द्रस्य विलुप्तिरहस्य सम्बद्धानि कानिचित् गोपनीय लेखपत्राणि सार्वजनिकरूपेण प्रकाशितानि। तदीयां 21st शततमीं जयन्तीमुपलक्ष्य केन्द्रप्रशासनेन एतद् विषयकं विवरणं सार्वजनिकरीत्या प्रकाशितमस्ति। वार्ताकक्षीयं विवरणं डीडी न्यूज। स्वतंत्रता भगवतीम् एव आराधयितुम् आजीवनं कृतश्रमो अयं नेता, वस्तुतः वंदनीयः एव।
एवं विधैः शूरवीरैः मेधाविभिश्च समलंकृता भारतीय संस्कृतिः सर्वतः सर्वथा च पूर्णत्व प्रतिपादिनी इति तु सत्यमेव। कतिचित् कालपूर्वं नवदिल्ल्यां सम्पन्ने प्राच्य विद्या सम्मेलने समवेतैः वैदेशिक विद्वद्भिः इदमेव प्रमाणितम्। तेषु एव अन्यतमः अस्ति चेक् गणतन्त्रस्य संस्कृत विद्वान् प्रोफेसर यारोस्लाव वासेकः। अस्मदीय वार्ताहरया सह संवाद प्रसंगे तेन संस्कृत भाषा विषये स्वीय प्रगाढाभिरुचिः विज्ञापिता। प्रस्तूयते एषः एव संवादः। हेलो व्यूअर्स, टुडे वी हैव विद अस प्रोफेसर यारोस्लाव वासेक फ्रॉम चेक रिपब्लिक। ही इज अ ग्रेट इंडोलॉजिस्ट And what's amazing about him is that he is well versed in Sanskrit. Right now he is teaching Sanskrit in Charles University, Prague. Let's see what he thinks about Sanskrit language. Namaskar sir, Namaskar. Welcome to DD News. Thank you. Sir, being from abroad, being from some other country, what is so fascinating that you found in Sanskrit language that you studied it and then after right now you are teaching also Sanskrit? The interests which you develop when you are young, and it is conditioned by the readings you obtain. And I was lucky to start between 10 and 15 with many books at that time in Czech. Somehow I felt I would like to study India as such. I started with Tamil, and immediately within half a year I understood that studying Tamil is also has to be accompanied by Sanskrit. So I devoted my studies to these two subjects very sincerely, and I also translated the Gita, for example. Srimad Bhagavad Gita. Srimad Bhagavad Gita, in which yes. language? Into Czech. Wow. Yeah. So, but of course, you know, it was only then in the course of time that I understood also that the Czech language and Slavonic languages as such are very close to Sanskrit in many respects. You know, some of the intellectuals started reading about Sanskrit and about Sanskrit grammar, and they found out that there were many words in common and also many grammatical forms. Sanskrit pachamaha in Czech is pecheme, pachatha in Czech is pechete, pachasi in Czech it's Pechesh. So there is much similarity between yes. Sanskrit and your own country's exactly. language. Exactly. Sir, what's your opinion about Sanskrit? Is it a language, literature, knowledge or reservoir of wisdom? Well, I think it is all of these. As the Brihadaranyaka has it, Purnamadah Purnamidam Purnat Purnam Mudachyate Purnasya Purnamadaya Purnameva Vashishyate Svaha. I don't think I have to translate it for you. So I think it stands not only for the sort of metaphysical background of our universe, but also for Sanskrit and all its component parts. It's full, and when full arises from full, and when you take full from full, it remains full. Sir, as people sometimes they say, Sanskrit is a dead language. Being a linguist, what do you think? Is it a dead language or a divine language which can never die? I was in fact always persuaded that the role of Sanskrit in modern India is very functional, very necessary, and of course you know, in recent times it was discovered that Sanskrit is spoken in a few villages in Madhya Desh and in Karnataka. Mm-hmm. Yeah, so it is a spoken language nowadays, and in last couple of years I've been also watching some of the internet programs where you teach spoken Sanskrit to youngsters. What's the conclusion then? It's not a dead language as it's certainly not. No. It is of course very rich heritage from the past, and rich heritage in the sense as a cultural language, but also a language of science,
you know, the India in this respect is unique. Sir, Sanskrit literature, it's very rich and vast. So what's your area of interest in Sanskrit? You know, I read with my students a bit of epics, mainly Ramayana, pieces of the Mahabharata as well, and then a bit of Kavya. In particular, I like the shloka, one shloka from the Mahabharata, which says, Yasya nasti nija prajna, kevalam tu bahu shrutah, nasa janati shastra artham, darvi suparasan yatha. If you don't have knowledge of your own, only have heard much, you don't know the meaning of the shastras, like the spoon does not know the tastes of soup, you know, because there are so many tastes in soup. Sir, how can this study and understanding of Sanskrit may contribute to the development of a human being in society and the country? Well, this is a very serious question. I think not only Sanskrit, Indology, Indian studies, or whatever you call it, with all its classical parts, language, literature, you know, religion, philosophy, they are important as subject helping to understand India. It started with Sanskrit. Indology started with Sanskrit language. Yes, yeah, exactly. So, sir, being an Indologist, what do you think? What should be the role of Indology in modern times? I think, you know, it is important for mutual understanding between nations. And all these classical branches of Indology should be known also to specialists who study international relations, international law, political science, sociology, etc., to facilitate easy understanding and then also respect. So you translated Gita? Yes, and there was a great interest in that book. The publishing house planned 5,000 copies. Okay. But they made inquiries into the shops, you know, and they got feedback orders. So they made 25,000, yeah, and still that was sold within a week. How popular it is. Yes, yes. Srimad Bhagavad Gita, it's popular even in your country. Yes. That too, yes. People, they are buying the books, the translation, yes, and then studying, yes, it. Definitely. That's really, yeah, a big deal. It is so close to Czech, or Czech is so close to Sanskrit. We are the cousins of India. You know, okay. Indians are our cousins, how cousins to put it, yes? Yeah. Thank you so much, Professor Yaroslav Vasek, for speaking to us on Vartavali DD News. Thanks a lot. Namaskar. Namaskar. Thank you very much. It was a great occasion, and I hope that this will inspire some questions, further, yeah, questions. Yes. Thank you. Namaskar. अमुना विद्वद्वरेण चेक संस्कृत भाषयोः अद्भुत साम्यं व्याख्यापितम्। अहो, अद्भुतः संयोगोऽयम्। तदीयमपि राष्ट्रं गणतन्त्रमेव। गणतन्त्रमयः परिवेशः अधुना सर्वत्र लक्ष्यते। अस्मदीय संस्कृत शिक्षणमपि अमुमेव प्रभावं लक्षयति। तर्हि जानीमः किमस्ति अद्य शिक्षणक्रमे। अभिनंदन है आप सभी का संस्कृत शिक्षण के इस गणतंत्र दिवसीय अंक में। जी हाँ, आज हम बात करने वाले हैं अपने राष्ट्रीय पर्व 26 जनवरी गणतंत्र दिवस के बारे में। हमारा पहला वाक्य है, पंचाशत अधिक एकोन विंशति शततमे वर्षे जनवरी मासे षड्विंशे दिने भारतीय संविधानम प्रभावकम जातम। पंचाशत अधिक एकोन विंशति शततमे वर्षे जनवरी मासे षड्विंशे दिने भारतीय संविधानम प्रभावकम जातम। संस्कृत में संख्या लिखते समय पहले छोटी संख्या फिर बड़ी संख्या लिखी जाती है। प्रभावकम जातम अर्थात लागू हुआ। अब है हमारा दूसरा वाक्य, अयमेव दिवसः गणतंत्र दिवसत्वेन घोषितः। अयमेव दिवसः गणतंत्र दिवसत्वेन घोषितः। 1930 में 26 जनवरी के दिन भारत को पूर्ण स्वराज दिलाने की प्रतिज्ञा की गई थी, इसीलिए देश के स्वतंत्र होने के बाद
26 जनवरी को ही संविधान लागू किया गया और इसे गणतंत्र दिवस के रूप में घोषित किया गया। अब है हमारा तीसरा वाक्य, शासन व्यवस्था कारिणी नियमावली संविधानम उच्यते। शासन व्यवस्था कारिणी नियमावली संविधानम उच्यते। 1947 में देश के स्वतंत्र होने के बाद संविधान निर्माण की प्रक्रिया में 2 वर्ष 11 महीने और 18 दिनों का समय लगा था। अब है हमारा चौथा वाक्य, लिखित रूपेण भारतीय संविधानम जगति बृहत्तमम अस्ति। लिखित रूपेण भारतीय संविधानम जगति बृहत्तमम अस्ति। संविधानम का अर्थ है सम्यक प्रकार से किए जाने वाला कार्य। इसी से संबंधित शब्द है विधान, विधायिका, विधानसभा इत्यादि। अब है हमारा पांचवा वाक्य, अस्मिन् दिने राजपथे सैन्य बलानां सांस्कृतिक विविधतायाः च प्रदर्शनं भवति। अस्मिन् दिने राजपथे सैन्य बलानां सांस्कृतिक विविधतायाः च प्रदर्शनं भवति। इस दिन राजपथ पर जल थल वायु सेना की परेड देश के पूरब से पश्चिम, उत्तर से दक्षिण तक के सभी भागों से संस्कृति की झलक लिए हुई झलकियां, लोक नृत्य इत्यादि प्रस्तुत किए जाते हैं। तो आप सब भी राजपथ पर होने वाली परेड में जाकर इस 67वें गणतंत्र दिवस के उत्सव में सम्मिलित हों। आप सबको राष्ट्रीय पर्व की बहुत बहुत शुभकामनाएं। नमोस्तु, चिरंजीवेत गणतंत्रम। जगति बृहत्तमं लिखित संविधानम अस्माकं भारतस्य महिमा अमुनैव तथ्येन स्फुटी भवति। यशी महाभागया सूचितं यत् सैन्य सामर्थ्य निदर्शकम् अस्ति अस्माकीनं गणतंत्र दिवस समायोजनम्। गणतंत्र दिवस समायोजनम्? ऋचे, किमपि स्मरामि अहम्। जानामि जानामि, मदीया श्रवण इच्छापि सा एव, तर्हि बोधयतु। अचिरमेव दिल्ली संस्कृत अकादम्यां गणतंत्र दिवसम् उपलक्ष्य आयोजिते कवि सम्मेलने राष्ट्रीय संस्कृत कविभिः वीररसभरिताः ओजपूर्णाः कविताः प्रस्तूय राष्ट्रप्रेमाप्लुतं वातावरणम् उपकल्पितम्। तर्हि तद्विषयकमेव वृत्तमेकमत्र प्रस्तूयते। गणतंत्र दिवसो नाम सह दिवसः यो हि सम्पूर्णेऽपि भारतवर्षे हर्षोल्लासेन राष्ट्रिय पर्वत्वेन च आमान्यते। तद्दिनं यदा भारतेन सम्पूर्ण प्रभुत्व सम्पन्न गणतंत्र राष्ट्रत्वेन विश्वपटले स्वीय प्रतिष्ठा प्रमाणिता। कवि सम्मेलने संपूर्ण भारतात् समवेतैः प्रायः 30+ कविभिः स्वीय राष्ट्रभावना लसिताभिः कविताभिः, कदाचित् व्यंग्यमाध्यमेन, कदाचित् च वीररसमाध्यमेन राष्ट्रभारत्याः वीरसुपुत्राः स्मारिताः। समुपस्थितजनानां हृदयेषु राष्ट्रभक्तिभावना प्रज्वालिता च। न वृथा कथनं भुवि भोग्यमिदं भज भारत देशवरम सुखदम। अद्य सर्वे वयम् ब्रूमहे प्रेमतः भारतम् भारतम् भाव्यताम् संततम्। माननीया बुधास्ते वदिष्यन्ति किम् ज्योतिषाम् पुत्र का भारतीया वयम्। शून्य शून्योऽप्यनन्तः शोणीनां नृत्यभूमिः तरणिविदुबुधाङ्गारकैर्दीप्यमानः सर्वेषामेव नित्यं सुगम इह ततः सर्वतोऽहं प्रसन्नः। वार्ता कक्षीय विवरणम् डीडी न्यूज। ऋचे, इमाः वीरश्री प्रेरिकाः कविताः आकर्ण्य जागर्ति मदीया स्फूर्तिः रणरागिणी च आविर्भवति। भोः वीरश्रीयुत संजय, पश्य अस्मदीयं सद्यस्तनं स्पर्धा गीतमपि अनयैव भावनया परिपूर्णं स्फूर्तिप्रदं चास्ति। उचितं वदसि।
गीतमस्ति कंधों से कंधे हैं मिलते कदमों से कदम मिलते हैं। अस्य गीतस्य गेयतानुकूल मौलिकानुवादाः चतुर्दश स्पर्धकैः प्रेषिताः। कंधों से मिलते हैं कंधे कदमों से कदम मिलते हैं हम चलते हैं जब ऐसे तो दिल दुश्मन के हिलते हैं। कंधों से मिलते हैं कंधे कदमों से कदम मिलते हैं हम चलते हैं जब ऐसे तो दिल दुश्मन के हिलते हैं। अब तो हमें आगे बढ़ते हैं रहना। अहो सत्यम अद्य तु निर्णय घोषणा दिवसः क्षिप्रिम सूचय संजय। निर्णय घोषणा त्वमेव सूचय अहमपि उत्सुकः। तर्हि श्रुण्वन्तु सर्वे कंधों से मिलते हैं कंधे इति गीतस्य गीयतानुकूल मौलिकानुवाद प्रेषकेषु अद्यतनी विजेत्री अस्ति हरियाणा राज्ये फरीदाबादतः अणिमा पाण्डेयः। युगपत सज्जा स्कंधा चरणैः सहं चरणानि यातेषु अश्मासु कंपन्ते शत्रुणां हृदयानि। युगपत सज्जा स्कंधा चरणैः सहं चरणानि यातेषु अश्मासु कंपन्ते शत्रुणां हृदयानि। अस्माभिः अधुना पुरतो हि साथ चलनीयम् अस्माभिः अधुना बन्धो इत्थमेव कथनीयम्। अस्माभिः अधुना पुरतो हि साथ चलनीयम् अस्माभिः अधुना बन्धो इत्थमेव कथनीयम्। मास्तु चिन्ता ज्वाला भूत्वाश्मं गलतं कुर्याम मास्तु चिन्ता मेघो भूत्वा शिखरेषु रमयेम। युगपत् सज्जाः स्कन्धा चरणैः समं चरणानि यातेषु अश्मासु कंपन्ते शत्रुणां हृदयानि। युगपत् सज्जाः स्कन्धा चरणैः समं चरणानि यातेषु अश्मासु कंपन्ते शत्रुणां हृदयानि। निष्क्रान्ता योद्धाय प्राणाहुतिं हि कुर्याम संप्राप्ते खलु लक्ष्ये सर्वे वयं हि विरमेम। भावपूर्णाः शुभाशयाः भवत्यै इदं चास्ति उपायनं भवत्कृते। साम्प्रतं च अभिनवं स्पर्धागीतं तिष्ठ तिष्ठ उपकुरु माम्। उपकुरु किमिदं मध्ये एव एहसान तेरा होगा मुझ पर दिल चाहता है वो कहने दो मुझे तुमसे मोहब्बत हो गई है मुझे पलकों की छांव में रहने दो एहसान तेरा होगा मुझ पर। जंगली इति चलचित्रात् अधिगतस्य अस्य गीतस्य गेयतानुकूल मौलिकानुवादः भवद्भिः स्पर्धकैः फरवरी मासस्य प्रथम दिनांकं यावत् अस्मभ्यं प्रेषणीयः। स्पर्धा निर्णयश्च तदनु षष्ठे दिनांके घोषयिष्यते। नियमानुरूपं प्रतीक्षन्ते अस्माभिः भवदीयाः गीतानुवादाः। इदानीं च भवतां दर्शकानां पत्रोल्लेखः। राहुल कुमार सिंह लिखति अहम् एतत् कार्यक्रमम् अद्य दृष्टवान् कार्यक्रमः मह्यं रोचते एतत् कार्यक्रमः संपूर्ण सप्ताह मध्ये भवेत्। धन्या राजकृष्णः लिखति वार्तावली द्वारा भारतस्य प्रत्येकं राज्यवासी एकया भाषया स्वीयाभिप्रायं प्रकटीकरोति चित्रकथाः अधिकं भवेयुः इत्यपि आशा अस्ति। वेदव्रत मिश्रः लिखति संस्कृतमेव अस्माकं मातृभाषा प्राचीनकाले परमियम् अधुना विस्मृतिं गतासीत् दूरदर्शनस्य दूरगामी फलदायी कल्याणकारी चास्ति आयोजनमिदम्। डॉक्टर संजीत कुमार झाः ब्रूते संस्कृतेन वार्तावलीं प्रस्तूय देशस्य संस्कृतज्ञानां छात्राणां कृते च महत् उपकारकाः भवन्तः भवत्यश्च नितराम् अभिनवः प्रकल्पोऽयं संस्कृतजगति। एवमेव आयत्यामपि भवद्भिः सह पत्रसम्पर्कम् अपेक्षामहे। अपि सङ्गृह्यते अस्मदीया सङ्केतावली इयमस्ति ddnews4sanskrit@gmail.com। फेसबुक ट्विटर सङ्केतसूत्रमपि सङ्ग्रहणीयं ddnews.sanskrit@gmail.com। संजय वार्तावल्याः अस्यांकस्य उपसंहारवेला सम्प्राप्ता निवेद्यन्ते दर्शकाः अनुज्ञापयितुं गच्छामो वयम्। गच्छामो वयम् नैव नैव
अस्मदीय संस्कृतौ किमपि गमनं भवति तत्तु पुनरागमनाय एव तर्हि निवेदनीयं विरमामो वयं पुनरागमनाय जयतु संस्कृतम् जयतु भारतम् युगपत् सज्जाः स्कन्धाः शरणैः समं चरणानि यातेषु अश्वासु कम्पन्ते शत्रूणां हृदयानि संवायो चले वीराणां गुञ्जायमानाः उत्पत्यका गुञ्जित धरा गुञ्जित नभः गुञ्जित वायुः गुञ्जित दिशा सर्वे मार्गा सर्वे पिनगा जयनादो विदधाति विजयेम वयं हि आजम् तज्जास्कन्धा चरणैः समं चरणानि यातेषु अश्मासु कम्पन्ते शत्रूणां हृदयाणि वीराणां गुञ्जायमानाः उत्पत्यकाः गुञ्जित धरा गुञ्जित नभः गुञ्जित वायुः गुञ्जित दिशा